राधे राधे। कुंज बिहारी श्री हरिदास। हरि भक्तों, आज हम श्रीमद् भगवत गीता के मूल पाठ का सप्तमो अध्याय अर्थात सप्तम अध्याय का श्रवण करेंगे। इस अध्याय का नाम है ज्ञान विज्ञान योग। मूल पाठ ही क्यों भक्तों, हिंदी का हमने प्लेलिस्ट में पूर्ण विवरण अपलोड किया हुआ है और वैज्ञानिक शोधों के अनुसार यह बात प्रमाणित हो चुकी है कि मूल पाठ का प्रभाव यदि सच्चे मन से और पूर्ण समर्पण के साथ श्रवण किया जाए तो किसी भी अन्य भाषा से अत्यधिक प्रभाव डालती है। जैसे किसी भी बीमार व्यक्ति को जब औषधि दी जाती है तो चाहे उसे उसका कंपोजिशन पता हो या ना पता हो, औषधि अपना कार्य निश्चित ही करती है। ऐसे ही मूल पाठ संस्कृत में श्रीमद् भगवत गीता का श्रवण अपना कार्य निश्चित ही करता है, क्योंकि संस्कृत ब्रह्मांड की और ब्रह्म की भाषा है। इसके शुद्ध श्रवण से हम सीधे ब्रह्म से जुड़ जाते हैं और इस बात में कोई भी शंका या संशय नहीं है। ये वैज्ञानिक शोधों में प्रमाणित भी हो चुका है। आइए अब श्रवण आरंभ करते हैं। श्री परमात्मने नमः। अथ सप्तमोऽध्यायः। श्री भगवानुवाच। मय्ययासक्मना पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु। ज्ञानं तेऽहं सविज्ञानमिदं वक्ष्याम्यशेषतः। यज्ज्ञात्वा ने भूयोऽन्यत् ज्ञातव्यमवशिष्यते। मनुष्याणां सहस्रेषु कश्चिद् यतति सिद्धये, यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः। भूमिरपो नलो वायुः खं मनो बुद्धिरेव च अहंकार इत्यं मे भिन्ना प्रकृतिरष्टधा। अपरेयमितस्तवन्यां प्रकृतिं विधिं मे परां जीवभूतां महाबाहो ययेदं धार्यते जगत्। एतद्योनिनि भूतानि सर्वाणीत्युपधारय अहं कृत्स्नस्य जगतः प्रभवः प्रलस्य यस्तथा। मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव। रससोऽहं पशु कौन्तेय प्रभास्मि शशि सूर्ययोः। प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु। पुण्यो गन्धः पृथ्व्यां च तेजश्च चास्मि विभावसौ। जीवनं सर्वभूतेषु तपश्चास्मि तपस्वी वशु। बीजं मां सर्वभूतानि वृद्धि पार्थ सनातनम्। बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम्। बलं बलवतां चाहं कामरागविवर्जितं। धर्माविरुद्धभूतेषु कामोऽस्मि भरतर्षभ। ये चैव सात्विका भावा राजसास्तामसाश्च ये मत एवैति तान् वृद्धि न त्वहं तेषु ते मयि। त्रिभिर्गुणं यैर्भावैरेभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम्। दैवी ह्योषा गुणमयी ममया दुरत्यया मामेव ये प्रपद्यन्ते मया मेतामतरन्ति ते। न मा दुष्कृतिनो मूढाः प्रपद्यन्ते नराधमाः। मय्यया प्रहितज्ञाना आसुरं भावमाश्रिताः। चतुर्विधा भजन्ते मां जनाः सुकृतिनो अर्जुन। आर्तो जिज्ञासुरथार्थी ज्ञानी च भरतर्षभ। तैषां ज्ञानि नित्ययुक्त एकभक्तिर्विशिष्यते। प्रियो हि ज्ञानिनोत्यर्थमहं स च मम प्रियः। उदाराः सर्व एवैते ज्ञानी त्वात्मैव मेव मतम्। अस्थितः स हि युक्तात्मा मामेव नुत्तमां गतिम्। बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते। वासुदेवः सर्वमिति स महात्मा सुदुर्लभः। कामैस्तैस्तैहृतज्ञानः प्रपद्यन्ते न देवताः। तं तं नियमास्थाय प्रकृतया नियताः स्वया। यो यो यां यां तनुं भक्तः श्रद्धया चिर्तुमिच्छति तस्य तस्याचलां श्रद्धां तामेव विदधाम्यहम्। स तया श्रद्धया युक्तस्तस्याराधनमीहते लभते च तत्तः कामान् मय्यैव विहितान् हितान्। अन्तवत्तु फलं तेषां तद्भवत्यल्पमेधसां। देवान् देवो यजो यान्ति मद्भक्ता यान्ति मामपि। अव्यक्तं व्यक्तिमापनं मन्यते मां बुद्धयः। परं भावमजानन्तो ममाव्ययमनुत्तमम्। नाहं प्रकाशः सर्वस्य योगमाया समावृतः। मढोऽयं नाभिजानाति लोको मामजमव्ययम्। वेदाहं समतीतानि वर्तमानानि चार्जुन। भविष्याणि च भूतानि मां तु वेद न कश्चन। इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत। सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप। येषां त्वन्तगतं पापं जाननां पुण्यकर्मणां ते द्वन्द्वमोहा निर्मुक्ता भजन्ते मां दृढव्रताः। जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृत्सन् मध्यात्मं कर्म चाखिलम्। साधिभूतानि दैवं मां साधियज्ञं च ये विदुः। प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः। तत्सदिति श्रीमद्भगवद्गीतासु। श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः। श्रीकृष्णार्पणमस्तु। राधे राधे।